ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे वयं सर्वादौ तावत् सम्भस्त्राजिनषणपिण्डेभ्यः फलात् इति वार्तिकस्य सर्वाणि उदाहरणानि दृष्टवन्तः। अजिनफला, षणफला, पिण्डफला इत्यादीनि उदाहरणानि दृष्टवन्तः। पाककरण इत्यादिना अत्र ङीष् प्राप्तः भवति, परन्तु एतेन सः ङीष् निषिध्यते, नाम टाब् एव तत्र भवति, नाम ङीष् प्रबाध्यते इति भावः। तदनन्तरं सदच्काण्डप्रान्तशतैकेभ्यः पुष्पात् इति अग्रिमं वार्तिकम् अस्माभिः पठितम्। सत्, अच्, काण्ड, प्रान्त, शत, एक एतेभ्यः परतः यदि पुष्प इति शब्दः भवति तदापि पाककरण इत्यादिना प्राप्तः ङीष् न भवति, परन्तु टाब् एव भवति। सत्पुष्पा इत्यादीनि उदाहरणानि अत्र दृष्टानि। ततः तत्र अग्रे वार्तिकं पठितं। शूद्रा च महत्पूर्वा जातिः। नाम शूद्रशब्दात् जातौ गम्यमानायां स्त्रीलिङ्गे उदाहरणं यदि वक्तव्यं तर्हि जातिलक्षणः ङीष् जातेरस्त्रीविषयादयोपधात् इत्यनेन उच्यते यः सः न भवति, परन्तु तत्र टाबेव भवति। अतः शूद्रा इत्येव भवति। नाम शूद्रात् शूद्रभार्यायाम् उत्पन्नायां तत्र टाबेव भवति, शूद्रा इत्येव उच्यते। पुंयोगश्चेत् शूद्रस्य पत्नी इत्येवं, तदा तु शूद्री इत्येव। ततः अमहत्पूर्वा किम् इत्युक्तं, नाम प्रत्युदाहरणं प्रस्तुतं। नाम महत्पूर्वशूद्रशब्दः यः, तस्मात् तु स्त्रियां जातौ विवक्षितायाम् अपि तत्र टाप् न भवति, परन्तु जातिलक्षणः ङीष् एव भवति इति। ततः कृञ्च, उष्णिः, देवविष एते हलन्ताः भवन्ति शब्दाः। अदन्तत्वाभावात् टाप् न प्राप्तः भवति। टाप् भवतु एतदर्थम् अजादिगणे एतेषां शब्दानां पाठः। तत्र टापि तु सति, नाम तत्र भाष्ये तावत् एतत् शब्दत्रयम् अदन्तत्वेन ध्वनितं वर्तते। अतः अदन्तत्वादेव टापत्र सिद्धः भवति इति तत्र वष्टिभागुरिरल्लोपम् इत्यादि सूत्रव्याख्यानवेलायां यत् व्याख्यायां पठितमासीत्, भाष्यादीन् विचारान् पुरस्कृत्य यत् पठितमासीत् तद् व्याख्यात्र अत्र स्मारितं। पक्षद्वयमपि आदाय अस्माभिः एतत् शब्दत्रयस्य सिद्धिः दृष्टा। तदनन्तरं ज्येष्ठा, कनिष्ठा, मध्यमा इति पुंयोगे अपि तावेव भवतु ङीष् न भवतु इत्येतदर्थम् एतत् शब्दत्रयस्य अजादिगणे पाठः इति तत्र पठितम्। ततः कोकिला इत्यत्र टावेव जातावपि अपेक्षितः, जातेरस्त्रीविषयादयोपधात् इति जातिलक्षणः ङीष् न प्रवर्तेत, तदर्थम् अजादिगणे पाठः अस्य शब्दस्य। ततश्च मूलान्नयः इति वार्तिकं पठितं। नाम नयः परतः मूल इति शब्दः भवति यदि, ततः अपि तत्र टाबेव भवति, न तु तत्र ङीष् भवति, एवं खलु। पाककरण इत्यादि
सूत्रप्राप्तं नीष् न भवति इति भावः। ततः प्रकरणानुरोधेन पूर्वं पठितं सूत्रं ऋन्नेभ्यो ङीप् इति अत्र स्मृतं। कर्तृदण्डिनी इति रूपद्वयं तत्र अस्माभिः साधितं। ततः तत्र सूत्रं पठितम् उगितश्च इति। तस्य सूत्रस्य अस्माभिः अर्थः दृष्टः। कः इति चेत् उगिदन्तात् प्रातिपदिकात् स्त्रियां ङीप् स्यात् इति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः च इत्थमासन्। तत्र उक्तं यत् उगितश्च उक् प्रत्याहारः उक् इत यस्य स उगित् उगिदिति पञ्चम्यन्तं तेन प्रातिपदिकात् इत्येतद् विशेष्यते तदन्तविधिः उगितवर्णग्रहणवर्जम् इत्युक्तेः समासप्रत्ययविधौ इति प्रतिषेधो न पूर्वसूत्रात् ङीबित्यनुवर्तते तदाह उगिदन्तात् प्रातिपदिकात् स्त्रियां ङीप् स्यात् इति। सम्यक् इति एतावान् विषयः तत्र अस्माभिः पठितः। ततः अग्रे इदानीं पठनीयं वर्तते। अयं गतपाठः चतुर्थः पाठः सम्पन्नः। अधुना तावत् स्त्रीप्रत्ययप्रकरणस्यास्य पञ्चमः पाठः अस्माकं क्रमे अग्रे आरब्धो भवति। अत्र पञ्चमे अस्मिन् पाठे व्याख्याम् अनुसरामः। आदौ तत्र कथयन्नस्ति उगिद् द्विविधं प्रातिपदिकम् उगिद् द्विविधं प्रातिपदिकं प्रत्ययश्च। उगित् प्रातिपदिकमपि भवति प्रत्ययोऽपि भवति। तत्र प्रातिपदिकमुदाहरति इति कथयन्नस्ति। तत्र प्रातिपदिकमुदाहरति भवति कथयति। सर्वादिगणे भवतु इति अव्युत्पन्नं प्रातिपदिकं पठितं स्मरेयुः भवन्तः। व्युत्पत्तिपक्षे यद्यपि भादेर्दवतुः इत्युच्यते खलु, न भाधातुः डवतु प्रत्यये सति तत्सिद्धं भवति इत्यपि खलु उच्यते। परन्तु अव्युत्पन्नत्वमपि भवति उणादीनाम् इत्यपि वयं पूर्वं पठितवन्तः स्म। किमुक्तं सर्वादिगणे भवतु इति अव्युत्पन्नं प्रातिपदिकं पठितं तस्य व्यपदेशिवत्वेन उगिदन्तत्वात् ङीप्। एवं खलु मानवः नाम प्रातिपदिकम् उगित् वर्तते, उगिदन्तं नास्ति। वा न वा? प्रातिपदिक उगित् वर्तते, उगिदन्तं नास्ति। नाम उगित् अन्ते यस्य तादृशं नास्ति, परन्तु प्रातिपदिकमेव उगित् वर्तते। उगित् यस्य सः उगित् यस्य तत् उगित् किं प्रातिपदिकम्। अतः सूत्रार्थस्तु कः कृतः उगिदन्तात्। एवं खलु। अतः व्यपदेशिवद्भावेन प्रकृतेः उगिदन्तात् ङीप् भवति इति उच्यते। एवं खलु। अग्रे ङपावितौ इत्युच्यते। नाम प्रकृते ङकारः पकारश्च इतिसंज्ञकः भवति। क्व ङीप् इत्यत्र कः अवशिष्यते इ इति अवशिष्यते। एवं खलु। अतः का स्थितिः जायते भवत् इ यतोहि भवतु इति उगिदन्तत्वं भजते तस्य उकारः इतिसंज्ञकः वर्तते। अतः तस्य इतिसंज्ञत्वात् लोपः भवति। अतः भवत् इ भवति
कथयति आच्छीनद्योर्नुं शप्ष्यनोर्नित्यमिति नुं न। कुतः? शत्रन्तत्वाभावात्। नाम ताभ्यां तु नुम् ताभ्यां यदि नुं विधेयः तर्हि शत्रन्तत्वम् अपेक्षितं। प्रकृते शत्रुप्रत्ययः नास्ति। प्रकृते तु प्रातिपदिकः उगित् अस्ति, उगितत्वात् ङी प्रत्ययः आगतः अस्ति। तद्भवत् इ भवति इति रूपं सिद्धं भवति। व्याख्याता कथयति उगितजाम् इत्यपि न। उगितजां सर्वनामस्थाने धातोः इत्यनेनापि अत्र नुं न। एतत् सूत्रत्रयं च अस्माभिः पूर्वं पठितमस्ति। किम्? आच्छीनद्योर्नुं शप्ष्यनोर्नित्यम् उगितजां सर्वनामस्थाने धातोः इति। इत्यपि न, नाम इदमपि न भवति। कुतः? सर्वनामस्थानत्वाभावात् इति। नाम सर्वनामस्थानत्वं नास्ति। कस्य? ङीपः अतः। कथयति अथ आं तर्हि एतावता किम् आयातं? भवत इ भवति सुप्रत्ययो भवति, तस्य हल्यादिना लोपः भवति। तच्च सर्वं शब्दाधिकारप्रकरणे विस्तरेण अस्माभिः पठितम्। अन्यानि च रूपाणि यथा ईकारान्तस्य सम्भवन्ति तद्वत् अत्रापि भवन्ति। तदपि अस्माभिः पूर्वं विस्तरेण पठितं। भवति, भवत्यौ, भवत्यः, भवतीं, भवत्यौ, भवत्यः, भवतीः, एवं खलु नदीवत् रूपाणि भवन्ति। सम्यक् अग्रे उच्यते। अथ द्वितीयम् उगितमुदाहरति। एवं खलु उगिद्विविधं भवति, प्रातिपदिकं प्रत्ययश्च। कथयति पचन्ति इति मूले उक्तं खलु, पचन्ति। तत्र कथयति पचेर्लटः शतरि नाम पचधातोः लट् इति प्रत्ययः आदौ क्रियते। एवं किल? ततः तस्य लटः स्थाने शत्रुप्रत्ययः भवति। लटश्शत्रुशानचापप्रथमासमानाधिकरणे अग्रे पठिष्यते। शपि शप् भवति मध्ये विकरणप्रत्ययत्वेन। पच् आ अत् पररूपे पचच्छब्दः। नाम अ अत् अनयोः अकारयोः पररूपं भवति। पच् अत् पचत्। सम्यक्। पचच्छब्दः नाम पचति इति शब्दः तत्र सिद्धो भवति। सम्यक्। तत्र कथयति तत्र शत्रुप्रत्ययः उगित्। एवं किल? तदन्तं पचत् नाम पचत् शब्दः उगिदन्तत्वं भजते। भवच्छब्दः भवतु शब्दः उगिदन्तत्वं न भजते। स तु शब्दः एव उगित् वर्तते, परन्तु व्यपदेशिवद्भावेन उगिदन्तत्वं तस्य उच्यते। व्यपदेशिवद्भावश्च शब्दाधिकारप्रकरणे अस्माभिः विस्तरेण पठितः। एवं किल? कथयति तत्र शत्रुप्रत्ययः उगित् तदन्तं पचत्। पचत् शब्दः लब्धः। कथयति यदि प्रातिपदिकं नाम पचत् इति प्रातिपदिकं तस्मात् ङीपि पचत् इ शप्ष्यनोर्नित्यम् इति नुमिति भावः। सूत्रं पठितं खलु? शप्ष्यनोर्नित्यं तत्र हलन्तनपुंसकलिङ्गप्रकरणे कः सूत्रार्थः? शप्ष्यनोः आपरः यः शतुः अवयवः तदन्तस्य नित्यं नुं स्यात् शीनद्योः परतः। अत्र नदी संज्ञकः इ परतः अस्ति। अतः शप्ष्यनोर्नित्यमित्यनेन नुमागमः भवति। अतः पचनत इ पचन् पचन्ति सुप्रत्ययः तस्य हल्यादिना लोपः भवति। पचन्ति इति रूपं सिद्धं भवति। सम्यक् अग्रे कथयति। आं तर्हि रूपाणि कथं? पचन्ति, पचन्त्यौ, पचन्त्यः। सम्यक्। नदीशब्दपदेव रूपाणि। कथयति यदि तु सर्वादिगणे पठितं भवतु इत्येतद् भादेर्डबतुः इति व्युत्पाद्यते
तदा उगित् प्रत्ययान्तस्यैव उदाहरणं बोध्यम् इति। तदा चेत् उगिदन्तत्वं भवति। यतोहि डबतु इति प्रत्ययः तत्र उगित् भवति। यदा व्युत्पत्तिपक्षः आश्रीयते, अव्युत्पत्तिपक्षे तु तत्र प्रातिपदिकमेव उगित् इति विवेकः। कथयति भूधातोः शतरि भू अत्। शपि ऊकारस्य गुणे अवादेशे भवच्छब्दात् ङीपितु शप्ष्यनोर्नित्यमिति नुमि भवन्ति इति रूपम्। अयमपि भेदः अत्र ज्ञेयः। भूधातोः शत्रन्तस्तु शत्रन्तः यः प्रयोगः तत्र तु भवन्ति इत्येव, एवं खलु। अतः भवति भवत्यौ भवत्यः, भवन्ति भवन्त्यौ भवन्त्यः इति शत्रन्तः प्रयोगः। भवति भवत्यौ भवत्यै इति शत्रन्तः न, भवच्छब्दस्य स्त्रियां सह प्रयोगः। उगितत्वात् ङीप् भवति इति विशेषः। उगितश्च इत्यनेन सूत्रेण सम्यक् अग्रे कथयति। न च भवच्छब्दस्य अव्युत्पन्नत्वे तस्य कथं व्यपदेशिवत्वेन उगिदन्तत्वम्। एवं खलु। नाम भवच्छब्दः अव्युत्पन्नत्वेन यदि आश्रीयते तर्हि तस्य कथं व्यपदेशिवद्भावेन उगिदन्तत्वं कथयति। व्यपदेशीवद्भावो अप्रातिपदिकेन इति वचनादिति वाच्यं। नाम इति न वक्तव्यं। नाम व्यपदेशिवद्भावः अप्रातिपदिकेन, नाम प्रातिपदिकस्य व्यपदेशिवद्भावः वक्तुं न शक्यते इति वचनं पुरस्कृत्य भवच्छब्दः यः अव्युत्पन्नः तस्य कथं व्यपदेशिवद्भावेन उगिदन्तत्वम् उच्यते इति पूर्वपक्षिणा आक्षिप्यते। कथयति प्रातिपदिकस्य तत्तत्स्वरूपेण ग्रहणे एव तत्प्रवृत्तेः इति कथयति। नाम तद् किं समाधानं किमुक्तं। प्रातिपदिकस्य तत्तत्स्वरूपेण ग्रहणे एव तत्प्रवृत्तेः। नाम प्रातिपदिकस्य स्वरूपं गृहीत्वा व्यपदेशिवद्भावः प्रवर्तते इति भावः। प्रातिपदिकस्य तत्तत् स्वरूपेण ग्रहणे एव, नाम प्रातिपदिकस्य स्वकीयं यद्रूपं वर्तते एवं खलु, तस्मिन् ग्रहणे कृते सति व्यपदेशिवद्भावस्य प्रवृत्तिः भवत्येव इति भावः। एवं खलु। नाम प्रातिपदिकस्य तत्र व्यपदेशिवद्भावं कुर्मः इति न, प्रातिपदिकस्य यत् स्वरूपम् अस्ति तस्य स्वरूपमादाय व्यपदेशिवद्भावं कुर्मः इति अत्र उच्यते। एवं खलु। इति अयं विचारः कदाचित् व्यपदेशिवद्भावचर्चायां शब्दाधिकारे प्रवृत्तः इति स्मरन्नस्मि। विशेषस्तु द्रष्टव्यः भवतु। नाम अधिकस्पष्टतायै व्यपदेशीवद्भावो प्रातिपदिकेन इत्यस्य वचनस्य आदौ स्पष्टता भाष्यादिग्रन्थेभ्यः प्राप्य ततः परम् अत्रत्यः विचारः पूर्णतया अवगन्तुं शक्यः। अथवा शेखरादिषु मृग्यं भवतु। अग्रे कथयति। उगिदजाम् इति सूत्रे इत्यादिग्रन्थः हलन्ताधिकारे गोमच्छब्दनिरूपणावसरे व्याख्यातः। एवं खलु। कुतः आरभ्यते चेत् उगिदजाम् इति सूत्रे अजग्रहणेन धातोः उगितकार्यं तर्हि अञ्चतेरेव इति नियम्यते तेन इह न उगिदजाम् इति सूत्रे इत्यादिग्रन्थः, नाम अत्र मूले यः ग्रन्थः वर्तते नाम उगिदजाम् इति सूत्रे इत्यादिग्रन्थः, नाम एषा पङ्क्तिः या मूले वर्तते। का पङ्क्तिः? तत्र उगिदजाम् इति सूत्रे अजग्रहणेन धातोः उगितकार्यं तर्हि अञ्चतेरेव इति नियम्यते। तत्र पूर्वम् अस्य व्याख्याता कृता वर्तते। नाम उगिदजां सर्वनामस्थाने इति सूत्रे अजग्रहणं कृतं वर्तते खलु। अतः तत्र नियमः क्रियते। नाम
उगितजां सर्वनामस्थाने धातोः इति खलु उच्यते। तत्र उच्यते धातोः चेत् उगितकार्यं, तर्हि अञ्चतेः एव, अन्यस्य न। अन्यः धातुः यदि उगित अस्ति तर्हि तस्य उगितकार्यं न भवति इति सिद्धान्तः अस्माभिः पूर्वं पठितः वर्तते गोमच्छब्दनिरूपणावसरे। अधातोः उगितः न लोपिनः अञ्चतेश्च नुं स्यात् सर्वनामस्थाने परतः इति खलु उच्यते। केन? उगितचां सर्वनामस्थाने धातोः इत्यनेन। परन्तु अत्र सिद्धान्तः अस्माभिः बहु अग्रे आगत्य गोमच्छब्दः यदा पठितः तदा प्रतिपादितः हलन्ताधिकारे। तत्र अजग्रहणसामर्थ्यात् एषः सिद्धान्तः ज्ञाप्यते। उगितकार्यं धातोः चेत् तर्हि अञ्चतेः नाम अचुगति पूजनयोः इत्येतस्य एव, नान्यस्य। तेनेह न उखासृत् इति तत्र अस्माभिः पठितमासीत्। मूले अपि एषः विचारः तत्र प्रवृत्तः आसीत्। कथयति तेनेति कथयति अञ्चु व्यतिरिक्तधातोः उगितकार्याभावलाभेन इत्यर्थः। अञ्चु व्यतिरिक्तधातुः नाम अञ्चु इति धातोः भिन्नः यः कोऽपि धातुः स्रंसु इत्यादयः यदि वर्तते उगितधातुः, तस्य उगितकार्याभावलाभेन नाम तस्य उगितकार्यं न भवति, उगितकार्यस्य अभावः तत्र भवति इति अर्थः। अतः तत्र रूपं निर्मीयते उखास्रत् इत्येव रूपं भवति तत्र। अयं सिद्धान्तः यदि पुनः विभ्रमाय कल्प्यमानः अस्ति तर्हि तदेव गोमच्छब्दनिरूपणावसरे अस्माभिः अवगत्य पुनः अत्र अवगमनं क्रियते यदि पूर्णतया स्पष्टता भवति। तत्र इदमेव उच्यते किं नाम तत्र उगितः सर्वनामस्थाने एतावदेव सूत्रं भवतु वा न वा? यतोहि अञ्चुधातुः तत्र उगित अस्ति एव खलु। अतः उगितत्वादेव अञ्चुधातोः अपि नुमादिकं सर्वं सेत्स्यति खलु, अथवा यत् सर्वनामस्थाने इत्यनेन क्रियमाणमस्ति तत् सेत्स्यति एव किल। अतः किमर्थं तत्र अञ्चुधातुः पठितः इति चेत् तत्र नियमः उच्यते, नियमशरीरमित्थम् उच्यते। धातोश्चेत् उगितकार्यं तर्हि अञ्चतेः एव भवतु, अन्यस्य न भवतु इति उच्यते। इति सिद्धान्तः ज्ञाप्यते। स एव सिद्धान्तः अत्र पुनः स्मर्यमाणः वर्तते, तावदेव स्मर्यमाणः वर्तते। अतः प्रकृते अन्ये ये उदितः वर्तन्ते धातवः तेभ्यः ङी प्रत्ययः न भवति, तेषु स्रंसु इति धातुः एकः वर्तते। अयं विचारः यद्यपि अत्र विस्तरेण वक्तव्यः इति नास्ति, तथापि व्याख्यात्र वदन्नस्ति, मूले च उच्यमानमस्ति, अतः उच्यते। यतोहि अयं सर्वोऽपि विचारः पूर्वं विहितः वर्तते हलन्ताधिकारे। सम्यक् कथयति उखास्रत्, अग्रे कथयति व्याख्याता। तत्र मूले उक्तम् आदौ किं क्विप् नाम उखास्रत् इत्युक्त्वा क्विप्, ततोपि पूर्वं किमुक्तम् तेनेह न नाम धातोश्चेत् उगितकार्यं तर्हि अञ्चतेः एव, अन्यः कश्चन धातुः उगित् यदि वर्तते तत्र उगितकार्यं न भवति इति सिद्धान्तः पूर्वम् आविष्कृतः वर्तते। अतः उखास्रत् नाम अत्र क्विप् प्रत्ययः वर्तते। कथयति उखाकुण्डी नाम पात्रविशेषः, उखायाः स्रंसते स्रंसु अवस्रंसने इति अर्थे सः धातुः भवति, उगित् भवति। एवमेव पर्णध्वत् इत्येतस्मिन् विषये अपि उच्यते। पर्णाध्वंसते, अत्र ध्वंसु धातुः भवति, ध्वंस् इति अवशिष्यते। तस्यापि विषये कथयति पिठ्रं स्थाल्युखाकुण्डम् इत्यमरः। स्रंसु ध्वंसु अवस्रंसने नाम धातुद्वयमपि इदं स्रंसु अपि च ध्वंसु अवस्रंसनार्थे सुपीत्यनुवृत्तौ क्विप् च इति क्विप् नाम प्रकृते क्विप् प्रत्ययः भवति सुपि उपपदे सति। तत्सर्वम् अग्रे पठिष्यते। उपपदसमासः सुबुलुक्,
मूले उक्तं खलु अनिदिताम् इति न लोपः। नाम उखा उपपदे सति स्रंस् इति धातोः क्विप्, एवमेव पर्ण इति उपपदे सति पर्णाध्वंसते इति विग्रहे पर्ण इति उपपदे सति ध्वंस् इति धातोः क्विप्, धातुद्वयमपि इदम् उदित्वं भजते। अनिदितां हलुधायाः इति सूत्रं पूर्वम् अस्माभिः पठितमेव अस्ति। एतेन सूत्रेण न लोपः भवति उभयत्रापि। स्रंस् इत्यत्र विद्यमानस्य नकारस्यापि लोपः भवति, ध्वंस् इत्यत्र विद्यमानस्य नकारस्यापि लोपः भवति। किमवशिष्यते? उखास्रस्, एवं खलु। पर्णध्वस् इति अवशिष्यते। सुबुत्पत्तिः जायते। कथयति हल्ङ्यायनसोर्लोपः, हल्ङ्यायनसोर्लोपः भवति। उखा स्रस् पर्णध्वस् इत्येव अवशिष्यते। अग्रे कथयति वसुस्रंसु ध्वंस्वनुडुहान्तः, सूत्रं पूर्वं पठितमस्ति अस्माभिः। इति दत्तम् एतेन उभयत्रापि सकारस्य दकारः भवति। उखास्रद् पर्णध्वद्, ततः अस्य दकारस्य विकल्पेन चर्त्वे सति उखास्रत् उखास्रद् पर्णध्वत् पर्णध्वद् इति रूपद्वयं सिद्धं भवति। मम पुस्तके मूले पर्णच्यत् इति किमपि लेखनदोषः जातः वर्तते, तत् सम्यक् कृत्वा पर्णध्वत् इति क्रियताम्। यदि भवतां पुस्तकस्य पाठः साधुः वर्तते तर्हि तु क्लेशः एव नास्ति। अग्रे उच्यते स्यादेवेति, नाम ङी विधिशेषः, ङी अत्र भवत्येव इति। न, तत्तु अग्रे उच्यते, परन्तु उखास्रत् पर्णध्वत् इत्यत्र ङी न भवति। उखास्रत् उखास्रंसु उखास्रंसः, एवं खलु। वंसु स्रंसु ध्वंसुनुडुहान्तः, कानि निमित्तानि सन्ति, किं किं परतः अपेक्षितं स्मर्यते सूत्रार्थः। वंसु कथमस्ति, वसुस्रंसु, तत्र प्रायः सर्वनामस्थानादिकम् आश्रितमिति स्मरामि। नैव, सान्तवस्वन्तस्य दः स्यात्, सान्तवस्वन्तस्य अपि च स्रंसादेः च, सम्यक् नास्ति, कथं वक्तव्यम्? आम्, तत्र पठितं सान्तवस्वन्तस्य स्रंस्वादेश्च एवं दः स्यात् इति। तुषाराट् इत्यादीनि रूपाणि यदा साधितानि तदा पठितं खलु। नैव, विद्वत्शब्दस्य यदा सिद्धिः कृता, नैव अनडुः इति शब्दः यदा साधितः तत्र अनडुद्भ्याम् इति भ्यामादौ परतः रूपाणि साधितानि, तदा इदं सूत्रं पठितमासीत्। मध्ये मध्ये अन्यत्रापि बहुत्र पठितम्। अस्तु, एवं किल। अतः तत्र वयं निमित्तं यदि पश्यामः तत्रुच्यते पदान्ते इत्युच्यते। अतः पदान्तत्वं यत्र यत्र लभ्यते तत्र तत्र इदं भविष्यति, अन्यथा न भविष्यति, एवं खलु। सुप्रत्यये लुप्ते सति पदान्तत्वं भवत्येव, औ जस् इत्यादिषु परेषु न भवति, एवं किल। अतः तत्र दत्वमपि न भवति। अतः उखास्रत् उखास्रद् उखास्रंसौ उखास्रंसः उखास्रंसम् उखास्रंसौ उखास्रंसः इत्येवं रीत्या तत्र रूपाणि ज्ञेयानि। उखास्रंसा उखास्रद्भ्याम् एवञ्च अग्रे रूपाणि ज्ञेयानि। तच्च हलन्ताधिकारे अस्माभिः विस्तरेण पठितमेव। अग्रे उच्यते स्यादेवेति। तर्हि किम् अत्र अवधानं कृतम् अस्माभिः, नाम उखास्रत् पर्णध्वत् अत्र उगिदन्तत्वं वर्तते, तथापि उगितश्चैत्यनेन ङीप् न भवति। कुतः? उगिजाम् इति सूत्रे अञ्चतेः ग्रहणात्
सिद्धान्तः ज्ञाप्यते धातोश्चेत् उगितकार्यं तर्हि अञ्चतेरेव तेन नान्यस्य धातोः उगितकार्यं भवति एवं खलु इति भावः। अतः ङीप् इत्यपि उगितकार्यं वर्तते, नुमादिकं यद्भवति तदपि अत्र न भवति इति भावः। सम्यक् अग्रे उच्यते स्यादेवेति ङीप् इति शेषः मूले कथितम् अञ्चतेस्तु स्यादेव प्राची प्रतीची इति। अञ्चतेस्तु भवत्येव, यतोहि तस्य तु उगितकार्यं भवत्येव। कथयति प्रपूर्वात् अञ्चतेः ऋत्विगदद्रिग सूत्रं पूर्वं पठितमेव अस्ति। ऋत्विगदद्रिगस्रग्दिगुढनिगञ्चुजुगुञ्चाञ्च इत्यादिना क्विन् अनिदितामिति न लोपः उगितत्वात् ङीप् प्र अच् इ प्राचि अचः इत्यकारलोपः मानवः प्र अपि च जौ इति दीर्घोऽपि भवति प्राच इ एतत् सर्वं हलन्ताधिकारविस्तरेण पठितमस्ति खलु अचः चौ इत्यादिकम् एवं प्रतीची इत्यपि सिद्ध्यति। सम्यक्। अतः अत्र तु ङीप् भवत्येव, यतोहि अञ्चतेः उगितकार्यं भवति अन्येषां धातूनां न भवति इत्युच्यते। अतः पश्यन्तु कथम् अस्माभिः शब्दाधिकारः पूर्वं पठितः अस्ति सम्यक्। अतः अत्रत्यः विषयः झटिति अवगम्यमानः वर्तते। परन्तु साक्षादेव स्त्रीप्रत्ययप्रकरणस्य आरम्भः कृतः यदि तर्हि तु क्लेशः भवत्येव वा न वा। अतः पौर्वापर्यस्पष्टतापूर्वकं ग्रन्थः पठ्यमानः यदि स्यात् नूनमेव तर्हि तत्र स्पष्टता जायते, समीचीनम् इति कश्चन विशेषः अत्रोक्तः। अधुना अग्रे गच्छामः। अग्रे किमुच्यते चेत् सूत्रम् अस्ति तदेव वनो रचा इत्यस्ति। तत्र व्याख्याता एव कथयन्नस्ति वनः रच इति छेदः। नाम एवं त्रीणि पदानि अत्र वर्तन्ते, एवं रीत्या अत्र पदच्छेदः कर्तव्यः इति भावः। कथयति र इति लुप्तप्रथमाकं तर्हि प्रथमं पदं किमन्तं वनः तत् पञ्चम्यन्तं वर्तते। वन् इत्यस्य पञ्चम्यन्तं र इति लुप्तप्रथमाकम्। अग्रे अकारः उच्चारणार्थः। क्व रेफे नाम र इत्यत्र यः अकारः अस्ति खलु स तु उच्चारणार्थकः भवति। चकारात् ङीप् एवम् उच्यते एवं किल, नाम स्वीक्रियते इति भावः। चकारात् ङीप् समुच्चीयते इत्यत्र उच्यमानं वर्तते। अतः तदपि अत्र बुद्धौ स्थापयामः। अग्रे कथयति वन इति पञ्चम्यन्तं तदुक्तमेव। तेन वन् प्रत्ययान्तं तदन्तं च विवक्षितम् एवं खलु। प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणं। प्रत्ययग्रहणे तदन्ताः ग्राह्याः एवं किल। वन् प्रत्ययान्तं नाम वनः इति पञ्चम्यन्तं किल इत्युक्तम्। अतः वन् प्रत्ययान्तं तदन्तं च विवक्षितम्। अत्र सा परिभाषा अपि अग्रे आगमिष्यति, पठ्यमाना वर्तते। का प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणं। वन् प्रत्ययान्तं तदन्तं च नाम वन् प्रत्ययान्तं यत् वर्तते तदन्तम् अपि अत्र विवक्षितं वर्तते इति भावः। अत्र इतोपि रहस्य विमोचनं भविष्यति अग्रे। नाम वन् प्रत्ययः यस्य अन्ते तदन्तः अपि अत्र विवक्ष्यमाणः वर्तते इति भावः। तत् सूत्रार्थकरणवेलायाम् इतोपि भविष्यति स्फुटः विषयः।
अस्तु, अग्रे कथयति। प्रातिपदिकात् इत्यधिकृतं तस्य अधिकारः अस्ति। किमुच्यते? वन्नन्तात् तदाह वन्नन्तात् वन्नन्तादित्यादिना मूले पश्यन्तु। वन्नन्तात् तदन्तात् च वन्नन्तं यस्य अन्ते वर्तते, एवं खलु? वन्नन्तात् वन् यस्य अन्ते वर्तते, वन्नन्तं च यस्य अन्ते वर्तते, तादृशात् प्रातिपदिकात् स्त्रियां ङीं स्यात्। तादृशात् प्रातिपदिकात् स्त्रियां ङीं प्रत्ययो भवति इति भावः। अत्र यदुक्तं खलु, नाम वन् इति पञ्चम्यन्तं, वनः इति पञ्चम्यन्तम् इति यदुक्तं तत् सत्यम्, अस्तु, अङ्गीक्रियते। परन्तु वन् इति प्रत्ययः इत्यपि उच्यमानं वर्तते। तर्हि प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति खलु उच्यते। आं सत्यं। तर्हि वन्नन्तम् अत्र ज्ञायते, सत्यं सत्यं। नाम वनः इत्यनेन वनः सूत्रे वन् इति प्रत्ययः गृहीतः, तस्य पञ्चमी अस्ति, अतः वन्नन्तम् इति अत्र ज्ञातं भवति। ततः प्रातिपदिकात् इत्यपि तत्र अनुवृत्त्या लभ्यते, वा न वा? तद् वन्नन्तम् इत्यनेन सह विशेष्यते, अतः तदन्तात् इत्यपि अर्थः लभ्यते इति भावः। वन्नन्तात् तदन्ताच्च प्रातिपदिकात् इत्यपि अर्थः लभ्यते। वन्नन्तं तु स्वीक्रियते एव, वन्नन्तं यस्य अन्ते वर्तते तादृशमपि प्रातिपदिकमत्र स्वीक्रियते, तच्च उदाहरणेषु स्फुटीभविष्यति। अतः द्विविधः विषयः अस्ति अत्र। वन्नन्तं तदन्तञ्च, अर्थात् वन्नन्तं यस्य अन्ते वर्तते तदन्तञ्च, तदन्ताच्च प्रातिपदिकात् स्त्रियां ङीं स्यात्। रश्चान्तादेशः इत्यपि खलु उक्तं, वा न वा? तस्य रेफान्तादेशोऽपि भवति इति भावः। नकारः अन्ते भवति, तस्य नकारस्य स्थाने रेफः भवति इति भावः। कार्यद्वयम् एतेन क्रियते। वन्नन्तात् अथवा वन्नन्तान्तात् प्रातिपदिकात् स्त्रियां, स्त्रीत्वविवक्षायां ङी प्रत्ययः भवति। अपि च वन्नन्तम् अथवा वन्नन्तान्तं यद् वर्तते तस्य अन्ते विद्यमानस्य स्थाने रेफादेशोऽपि भवति इति कार्यद्वयम्। सम्यक्। अन्तादेश इति मूले उक्तं खलु, रश्चान्तादेशः इति। अग्रे कथयति प्रकृतेरिति शेषः। प्रकृतेः अन्त्यः यः वर्तते तस्य स्थाने रेफान्तादेशोऽपि भवति इति भावः। सम्यक्। अग्रे कथयति नान्तत्वादेव ङी प्राप्तः तत्सन्नियोगेन रेफमात्रमिह विधेयम्। ऋन्नेभ्यो ङी इति खलु पूर्वं पठितं। किमुच्यते? ऋकारान्तेभ्यः नकारान्तेभ्यः ङी प्रत्ययः भवति इति। अतः वस्तुतः प्रकृते ऋन्नेभ्यो ङीप् इत्यनेन एव ङी प्रत्ययः सिद्धो भवति, परन्तु तत्सन्नियोगेन, नाम तादृश नान्तसन्नियोगः यः ङी प्रत्ययः भवति, तादृश ङी प्रत्यये परतः तत्र तस्य नकारस्य रेफान्तादेशोऽपि भवति यदि सः नकारान्तः शब्दः अथवा नकारान्तं तत् प्रातिपदिकं वन्नन्तम् अपि भवति तर्हि। सम्यक्। अग्रे उच्यते सामान्येति। मूले उक्तं वन्निति क्वनिप् वनिपां सामान्यग्रहणम् इति। तत्र सुयजोर्मनिप् आतो मनिन् क्वनिप् मनिपश्च इति एतत् सूत्रद्वयेन एते प्रत्ययाः विधीयन्ते खलु। मुनिप्, क्वनिप्, मुनिप् सर्वेषामपि वन् इत्येव अवशिष्यते। अतः यस्य यस्य प्रत्ययस्य वन् इति अवशिष्यते सः सर्वोऽपि अत्र गृह्यते इति भावः। वन् इति वनिप् क्वनिप् वनिपां सामान्यग्रहणम् इति।
कथयति सामान्येति अनुबन्धविनिर्मुक्तवन्ग्रहणस्य त्रिष्वपि साधारणत्वादिति भावः। मानव वनिप् वा भवतु क्वनिप् वा भवतु वनिप् वा भवतु एतेषां त्रयाणामपि अनुबन्धलोपादिकं विधाय अवशिष्टः भवति वन् इति। अतः सर्वेषामपि साधारणतया वन् इत्येव अवशिष्यते। अतः सर्वेषामपि अत्र ग्रहणं त्रयाणामपि भवति इति भावः। सम्यक् एवं खलु। इदानीम् अग्रे उच्यते ननु वन् ग्रहणेन वन् प्रत्ययान्तं तदन्तं च कथं लभ्यते इति शङ्का आदौ अस्ति खलु। इति शङ्का अपि जायते खलु। वन् ग्रहणेन वन् प्रत्ययान्तं तदन्तं च कथं लभ्यते इत्यतः मया सामान्येन पूर्वमुक्तं, परन्तु विशेषेण अत्र उच्यमानं वर्तते। अपि च असकृत् बहुषु प्रकरणेषु अस्माभिः तत्र पूर्वं प्रत्ययग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् इति तत्र यत् इदं या एषा परिभाषा श्रुता सा अधुना पठ्यमाना वर्तते मूले अत्र ग्रन्थे। तदेव पूर्वपक्षः सम्यक्तया श्रोतव्यः। ननु वन् ग्रहणेन वन् प्रत्ययान्तं तदन्तं च कथं लभ्यते इत्यतः आह प्रत्ययग्रहण इति परिभाषा अस्ति मूले। प्रत्ययग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् इति। प्रत्ययग्रहणे सप्तम्यन्तं भवति, यस्मात् पञ्चम्यन्तं, सः प्रथमान्तं, विहितः प्रथमान्तं, तदादेः षष्ठ्यन्तं, तदन्तस्य षष्ठ्यन्तं, ग्रहणमिति प्रथमान्तं। सम्यक्। तत्र उच्यते व्याख्याता परिभाषायाः सरलार्थं विधाय बोधयति। यस्मात् प्रकृतिभूतात्, वार्तिके यस्मात् इति आगतं खलु, तस्य अर्थः कः अवगन्तव्यः इति कथयति। यस्मात् अर्थात् प्रकृतिभूतात् शब्दात्, नाम प्रकृतिभूतः यः शब्दः वर्तते, प्रकृतिः च द्विविधा भवति इति वयं जानीमः एव। यस्मात् प्रकृतिभूतात् शब्दात् यः प्रत्ययो विहितः तदादेः सः प्रकृतिभूतः शब्दः एवं खलु। तदादेः इत्यस्य अर्थं कथयन् अस्ति। एतावता यस्मात् इत्यस्य अर्थम् उक्तवान्। किं? प्रकृतिभूतात् शब्दात् यः प्रत्ययः विहितः, यस्मात् प्रत्ययग्रहणे यस्मात् स विहितः, सः नाम कः? प्रत्ययः विहितः। तदादेः तदन्तस्य ग्रहणम् इत्युक्तं खलु। तदादेः इत्यस्य अर्थः उच्यते सः प्रकृतिभूतः शब्दः आदिः यस्य तस्य, सः प्रकृतिभूतः शब्दः आदिः यस्य तस्य, तदन्तस्य च, तदन्तस्य सः प्रत्ययः अन्तः यस्य समुदायस्य तस्य च ग्रहणम् इति कथयति। प्रकृतिप्रत्ययसमुदायस्य तन्मध्यवर्तिनश्च ग्रहणम् इत्यर्थः इति। नाम प्रकृतिप्रत्ययसमुदायस्य तु भवत्येव ग्रहणं, तन्मध्यवर्तिनः अपि ग्रहणं भवति इति कथयति। तिङतिङः इत्यत्र तिङ्ग्रहणेन शबादिविकरणस्यापि ग्रहणार्थं तदादिग्रहणम् इति। तदादिग्रहणं कुतः? तदादिग्रहणस्य किं प्रयोजनं? नाम तदेव तिङतिङः इति निघातस्वरविधायकं सूत्रमग्रे पठिष्यते अस्माभिः। तिङ्ग्रहणेन शबादिविकरणस्यापि ग्रहणार्थं तदादिग्रहणं। नाम यस्मात् प्रत्ययः विहितः, तत्र यदि प्रकृतिः धातुरूपा वर्तते, तत्र तिङ्प्रत्ययः विहितः, तत्र केवलस्य धातोः एव ग्रहणं न भवतु, विकरणस्यापि ग्रहणं तत्र भवतु। एतदर्थं प्रकृतपरिभाषायां तदादिग्रहणं कृतं वर्तते। तच्च तिङतिङः इति सूत्रपठनवेलायाम् अथवा मध्ये क्वचित् यत्र चर्चा करिष्यते तत्र अथवा मध्ये प्रसङ्गानुरोधेन वा वयं तदादिग्रहणस्य विषये अग्रे पठिष्यामः। सम्यक्। अग्रे कथयति
यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गम् इति सूत्रे इयं परिभाषा भाष्ये स्थिता। भाष्ये एषा परिभाषा अत्र अस्मिन् सूत्रे यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गम् नाम अङ्गसंज्ञाविधायके सूत्रे स्थिता वर्तते, तत्र पठ्यते, तत्र पठिता वर्तते इति भावः। सम्यक्। तेन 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 किमायातं मूले अवलोक्यताम्। तेन प्रातिपदिकविशेषणात् विशेषणात् तदन्तान्तम् अपि लभ्यते इति। एवं खलु? तदेव एतद् मया लाघवेन किञ्चित् पूर्वम् उक्तमासीत्, परन्तु परिभाषायाः पठनानन्तरं भवन्तः इतोपि स्पष्टतया ज्ञास्यन्ति सप्रमाणम् इति अधुना अत्र उच्यमानं वर्तते। एवं खलु? तेन तेन अर्थात् वन्नन्तेन प्रातिपदिकादित्यधिकृतस्य विशेषणात् पुनः तदन्तविधिलाभः इति भावः। एवम् अस्ति। नाम अत्र द्विः तदन्तविधिः भवति। एकवारं तु वन् प्रत्ययग्रहणे सति वन् प्रत्ययान्तः गृह्यते। पुनः प्रातिपदिकग्रहणे प्रत्ययग्रहणे यस्मात् सः विहितस्तदादेस्तदन्तस्य ग्रहणमिति परिभाषया तत्र तदन्तान्तमपि गृह्यते। नाम वन्नन्तान्तम् अपि अत्र गृह्यते। वन्नन्तं यस्य अन्ते वर्तते तादृशमपि अत्र गृह्यते इति भावः। तच्च उदाहरणे स्फुटीभविष्यत्येव इत्यस्ति। अग्रे कथयति न चैवं सति वन्नन्तस्य कथं लाभः इति वाच्यं येन विधिस्तदन्तस्य इत्यत्र स्वं रूपं शब्दस्य शब्दसंज्ञा इत्यतः स्वम् इति अनुवर्त्य विभक्तिविपरिणामेन स्वस्य च इति व्याख्यानादिति भावः। तत्र किमाक्षिप्तं न चैवं सति वन्नन्तस्य कथं लाभः इति वाच्यं। नाम वन्नन्तस्य प्राप्तिः कथं भवति? तदन्तविधिना खलु इत्येव खलु उक्तं। नाम अत्र पुनः तदन्तविधिं कृत्वा वन्नन्तान्तमपि स्वीक्रियमाणं वर्तते इति खलु। अतः तत्र उच्यते येन विधीयते इत्यत्र स्वं रूपं शब्दस्य शब्दसंज्ञा इत्यतः स्वम् इत्यनुवर्त्य विभक्तिविपरिणामेन स्वस्य च इति व्याख्यानादिति भावः। एवं खलु? तदन्तस्यापि बोधकः भवति स्वस्य चापि इति खलु तत्र उक्तम्। अतः तदन्तविधिना अत्र तदन्तस्य लाभः भवति। पुनः एतया परिभाषया पुनः याः तदन्तविधिः उच्यते तेन तदन्तान्तस्यापि लाभः भवति इति भावः। वन्नन्तस्य तु भवति एव, वन्नन्तान्तस्यापि लाभः भवति इति भावः। सम्यक्। तदेतत् अपि शब्देन सूचितम् इति। एवं खलु? तत्र तेन प्रातिपदिकग्रहणविशेषणात् तदन्तान्तम् अपि लभ्यते। अपि नाम अपि इत्यनेन तदन्तमपि लभ्यते, तदन्तान्तमपि लभ्यते। अर्थात् वन्नन्तार्थोऽपि अत्र येन विधितं तस्य इति तत्र परिभाषया लभ्यते, सूत्रपरिभाषया लभ्यते। किञ्च अनया परिभाषया पुनः अत्र तदन्तविधिना प्रातिपदिकात् इति अनुवृत्त्या च, यतोहि प्रातिपदिकादि अनुवृत्त्यैव अत्र विशेषणत्वं लब्धं खलु। पुनः तदन्तविधिः उत्पन्नः, पुनः तदन्तविधौ सति तत्र तदन्तान्तः अपि अत्र अर्थः लब्धः इति भावः। एवं किल? अग्रे कथयति वन्नन्तम् एव व्यपदेशिवत्वेन वन्नन्तान्तमिति केचित् केचन अत्र एवमपि व्याख्यानं स्वीकुर्वन्ति। नाम वन्नन्तम् एव व्यपदेशिवद्भावेन वन्नन्तान्तत्वं भजते। ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति तु स्त्रियाम् इत्येतस्मिन् अधिकारे न प्रवर्तते। नाम तदन्तविधेः कश्चन निषेधः पूर्वं तत्र अस्माभिः मध्ये चर्चितः। ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति, अत्र वन्नन्तस्य प्रातिपदिकस्य ग्रहणमेव कृतं वर्तते, तर्हि तदन्तविधिः कथं स्यात् कथयति इति तु स्त्रियाम् इत्येतस्मिन् अधिकारे न प्रवर्तते। पूर्वमपि पठितं, स्त्रीप्रत्ययस्य प्रकरणस्य आरम्भे एव इदमपि पठितम् अस्माभिः। शूद्राजा महत्पूर्वा जातिः इत्यत्र अमहत्पूर्वेति लिङ्गात् तत्र उक्तमेव। ग्रहणवता प्रातिपदिकेन तदन्तविधिर्न भवति इत्यत्र शूद्रा च महत्पूर्वा इत्यत्र महत्पूर्वा इति लिङ्गं भवति।
अतः तदन्तविधिः भवत्येव इति भावः। सम्यक् कथयति अथ वन्नन्तान्तमुदाहरति इति। एवं खलु वन्नन्तं पश्चात् उदाहरिष्यति, आदौ वन्नन्तान्तम् उदाहरति, नाम वन् यस्य अन्ते वर्तते तदन्तं यद् वर्तते, नाम वन्नन्तं यस्य अन्ते वर्तते तद् उदाहरणं प्रस्तौति इति भावः। सम्यक्। तर्हि तत्र उदाहरणमस्ति सुत्वानम् इति। तत्र शून्य अभिषवे इत्यस्ति। एवं खलु अभिषवो नाम स्नानः भवति, यज्ञाङ्गस्नानं, यज्ञाङ्गस्नानार्थे अथवा स्नानार्थे अपि अयं धातुः प्रयुज्यते। षोपदेशः धात्वादेशः सह इत्यनेन षकारस्य स्थाने सकारः भवति। ततः सुयजोर्ङुनिप् इत्यनेन ङुनिप् प्रत्ययः भवति, तस्य वन् अवशिष्यते। का स्थितिः जायते? सु वन्। लक्ष्यं किमस्ति? अतिसुत्वरी। तस्य विग्रहः कथं प्रदत्तः वर्तते मूले? सुत्वानम् अतिक्रान्ता अतिसुत्वरी। ततः का स्थितिः जाता? सु वन्। कथयति ह्रस्वस्य पितिकृति तुक् इत्यनेन तुगागमः भवति। सु त वन्, सुत्वन् शब्दः सिद्धः। सम्यक्। सुत्वा सुत्वानौ सुत्वानः एवं रूपाणि पुंसि भवन्ति। तत् कथयति अग्रे। मूले उक्तं विग्रहं व्याख्याता अनुसरन् अस्ति। कथयति सुत्वानमतिक्रान्ता इति विग्रहे अत्यादयः इति समासः अग्रे पठिष्यते। अत्यादयः क्रान्ताद्यर्थे द्वितीयया इत्यनेन समासः भवति सुब्लुकि ङीप्। सुब्लुक् भवति ङीप् च प्रवर्तते। नकारस्य रत्वम् एतेनैव सूत्रेण केन? वनोरच किमायातम्? अतिसुत्वर् ई अतिसुत्वरी सुप्रत्ययः हल्ङ्यानासोर्लोभः अतिसुत्वरी अतिसुत्वर्यौ अतिसुत्वर्यः इत्येवं रूपाणि नदीशब्दवत् भवन्ति। सम्यक्। तर्हि वन्नान्तं किं? सुत्वन् शब्दः। वन्नन्तान्तं किम्? अतिसुत्वन् शब्दः। अतः ततः अपि ङीप् भवतु नकारस्य च रेफः भवतु इत्येतदर्थं तत्र प्रत्ययग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य च ग्रहणमित्युच्यते। सम्यक्। अग्रे उच्यते अतिधीवरी। तत्र धीवर शब्दस्य धीवन् इति शब्दस्य आदौ सिद्धिं कथयति। डुधाय धारणपोषणयोः इति धातुः, तस्य धा इति अवशिष्यते। आतो मनिन् कुनिपश्च इति एतेन सूत्रेण अन्येभ्यो विदृश्यते इति भाषायामपि क्वनिप् आतो मनिन् इत्यादिना छन्दसि भवति, परन्तु अन्येभ्यो विदृश्यते इति क्वचित् भाषायामपि भवति, नाम लोके अपि भवति इति भावः। का स्थितिः जाता? धा वन् घुमास्थाकापाजहातिसाङ्घलि इति एकम् अग्रे पठिष्यते सूत्रम्। इति ईत्वम् एतेन धा इत्यत्र विद्यमानः यः आकारः तस्य ईत्वं विधीयते। धीवन् एवं खलु। धीवन् शब्दस्य धीवा धीवानौ धीवानः धीवानं धीवानौ धीवनः एवं रूपाणि भवन्ति। तत्र कथयति व्याख्याता धीवानम् अतिक्रान्ता इति विग्रहे अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति समासः। सम्यक्। का स्थितिः लभ्यते? अतिधीवन् नाम तदेव समासः प्रातिपदिकसंज्ञा सुब्लुक् इत्यादिकं कृत्वा अतिधीवन् इति लभ्यते। एवं खलु। ङीप् रश्च नाम वनोरच इत्यनेन अतिधीवर अतिधीवरी सुप्रत्ययः हल्ङ्यादिनसोर्लोपः अतिधीवरी इति रूपम् इति कथयति व्याख्याता। अतः अतिधीवरी अतिधीवर्यौ अतिधीवर्यः एवं नदीवत् रूपाणि ज्ञेयानि। इदमपि वन्नन्तान्तस्य उदाहरणं वर्तते। अग्रे कथयति भाष्ये तु ध्यायतेः
क्वनिपि सम्प्रसारणे हलः इति दीर्घ इति स्थितम् इति। नाम ध्यै चिन्तायाम् इति धातोः क्वनि प्रत्ययः कृतः वर्तते, सम्प्रसारणं कृतं वर्तते, सम्प्रसारणं च कृत्वा हलः इत्यनेन दीर्घे सति तत्र धीवन् इति शब्दः साधितः वर्तते इति। व्याख्यात्र प्रकारद्वयमपि अत्र उपस्थापितम्। अस्तु, अग्रे वन्नन्तस्य उदाहरणम् इदानीं ददाति। शर्वरीति कथयति श्रुहिंसायाम् इति कश्चन धातुः। सम्यक्। आतो मनिन् क्वनि वनिपश्च अन्येभ्यो दृश्यते इति भाषायामपि वनिपु नाम कस्मात् धातोः श्रु इति धातोः वनिप् वनिपः वन् इति अवशिष्यते। का स्थितिः? श्रु वन् इति स्थितिः जाता। ततः कथयति सार्वधातुकार्धधातुकयोः इति गुणः। ऋ इत्यस्य स्थाने अर् इति गुणः भवति। शर्वन् वनोरच इति ङीप्रश्च ङीप् भवति, नकारस्य च रेफः भवति। शर्वर् ई एवं खलु। शर्वरी इति सिद्धं भवति। तर्हि पश्यन्तु, वन्नन्तस्य इदम् उदाहरणं। पूर्वं अतिसूत्वरी अतिधीवरी इति तु वन्नन्तान्तस्य उदाहरणद्वयम् अस्माभिः पठितं। सम्यक्। अग्रे तदेव व्याख्यात्र अधुना उच्यमानमस्ति स्पष्टतायै। वन्नन्तस्योदाहरणमेतत् नाम शर्वरी इति वन्नन्तस्य उदाहरणम् अस्ति इति भावः। कथयति अतिशर्वरी नाम अतिशर्वरी पाठे तु इदमपि वन्नन्तस्योदाहरणं नाम क्वचित् अतिशर्वरी इत्यपि दृश्यते शर्वरी इत्यस्य स्थाने। यदि तथा पाठः तर्हि तु इदमपि वन्नन्तान्तस्य उदाहरणं भवति, न तु वन्नन्तस्य उदाहरणम् इति भावः। यतोहि शर्वरी सुत्वरी धीवरी इत्यादयः ये वर्तन्ते ते वन्नन्तत्वं भजन्ते। एवं खलु। अतिसुत्वरी अतिधीवरी इत्यादीनां तु वन्नन्तान्तत्वं वर्तते, नाम वन्नन्तम् एतेषां शब्दानाम् अन्ते वर्तते इति भावः। सम्यक्। अग्रे सुत्वरी धीवरी शर्वरी इति वन्नन्तस्य उदाहरणानि तानि च अस्माभिः तत्र च क्लेशः नास्ति। धीवन् शब्दः शर्वन् शब्दः सुत्वन् शब्दः यथा साधितः केवलात् तस्मात् ङीप् अपि च नकारस्य स्थाने रेफः सुत्वरी धीवरी शर्वरी इत्यादयः शब्दाः साधयितुं शक्यते, क्लेशो नास्ति, न स्यात्। सम्यक्। इति अत्र कश्चन विशेषः। अग्रे वार्तिकमस्ति, तद् वार्तिकमपि पश्यामः। किमुच्यते? वनो न हष इति वक्तव्यम् इत्यस्ति। तत्र वनः इति पञ्चम्यन्तं, हषः इति षष्ठ्यन्तम् इति चिन्तयामि। पश्यामः, सूत्रार्थकरणसमये स्पष्टता भविष्यति। कथयति पूर्ववद् वन्नन्तं वन्नन्तान्तञ्च गृह्यते। नाम अस्मिन् वार्तिके अपि वन्नन्तं वन्नन्तान्तञ्च गृह्यते इति भावः। एवं खलु। कथयति हष इति पञ्चमी इति अग्रे कथयन्नस्ति। हष इत्यत्र तु पञ्चमी विभक्तिः वर्तते इति भावः। परन्तु हष इत्यत्र यदि पञ्चमी अस्ति तर्हि तत्र वनः इत्यत्र का विभक्तिः? पश्यामः, वार्तिकस्य अर्थपठनेन ज्ञातुं भविष्यति। पूर्ववद् वन्नन्तं वन्नन्तान्तञ्च गृह्यते। अग्रे उच्यते हष इति पञ्चमी तेन च धातोः इत्यधिकृत्य विहितेन वना आक्षिप्तं धातोः इत्येतस्य विशेष्यते तदन्तविधिः। ङीबिति रश्च इति चानुवर्तते तदा हषन्ताद् इत्यादिना। नाम सूत्रार्थः अत्र नैव, वार्तिकस्य अर्थः अत्र अस्ति उच्यमानः। अस्तु, अस्य अर्थपूर्वकं चिन्तनं वयम् अग्रिमे पाठे करिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव मङ्गलं
कुर्मः मुनित्रयीन् नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे एषः पञ्चमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः।